श्री गणेश अष्टोत्तर शतनामावलिः। ॐ गणेश्वराय नमः। ॐ गणक्रीडाय नमः। ॐ गणनाथाय नमः। ॐ गणाधिपाय नमः। ॐ एकदंष्टाय नमः। ॐ वक्रतुण्डाय नमः। ॐ गजवक्त्राय नमः। ॐ महोदराय नमः। ॐ लम्बोदराय नमः। ॐ धूम्रवर्णाय नमः। ॐ विकटाय नमः। ॐ विघ्ननायकाय नमः। ॐ सुमुखाय नमः। ॐ दुर्मुखाय नमः। ॐ बुद्धाय नमः। ॐ विघ्नराजाय नमः। ॐ गजाननाय नमः। ॐ भीमाय नमः। ॐ प्रमोदाय नमः। ॐ आमोदाय नमः। ॐ सुरानन्दाय नमः। ॐ मदोत्कटाय नमः। ॐ हेरम्बाय नमः। ॐ संबराय नमः। ॐ शम्भवे नमः। ॐ लम्बकर्णाय नमः। ॐ महाबलाय नमः। ॐ नन्दनाय नमः। ॐ अल्मपटाय नमः। ॐ अभीरवे नमः। ॐ मेघनादाय नमः। ॐ गण्यगजाय नमः। ॐ विनायकाय नमः। ॐ विरूपाक्षाय नमः। ॐ धीरसूराय नमः। ॐ वरप्रदाय नमः। ॐ महागणपतये नमः। ॐ बुद्धिप्रियाय नमः। ॐ क्षिप्रप्रसादनाय नमः। ॐ रुद्रप्रियाय नमः। ॐ गणाध्यक्षाय नमः। ॐ उमापुत्राय नमः। ॐ अग्नासनाय नमः। ॐ कुमारगुरुवे नमः। ॐ ईशानपुत्राय नमः। ॐ मूषकवाहनाय नमः। ॐ सिद्धिप्रियाय नमः। ॐ सिद्धिपतये नमः। ॐ सिद्धाय नमः। ॐ सिद्धिविनायकाय नमः। ॐ अविघ्नाय नमः। ॐ तुम्बुरवे नमः। ॐ सिंहवाहनाय नमः। ॐ मोहनीप्रियाय नमः। ॐ कटङ्कटाय नमः। ॐ राजपुत्राय नमः। ॐ सालकाय नमः। ॐ संमिताय नमः। ॐ अमिताय नमः। ॐ कुष्माण्डसां सम्भूत्यै नमः। ॐ दुर्जयाय नमः। ॐ धुर्जयाय नमः। ॐ जयाय नमः। ॐ भूपतये नमः। ॐ भुवनपतये नमः। ॐ भूतानां पतये नमः। ॐ अव्याय नमः। ॐ विश्वकर्त्रे नमः। विश्वमुखाय नमः। विश्वरूपाय नमः। निधये नमः। घृणये नमः। कवये नमः। कवीनां वृषभाय नमः। ब्रह्मण्याय नमः। बृहस्पतये नमः। ज्येष्ठराजाय नमः। निधिपतये नमः। निधिप्रियपतिप्रियाय नमः। हिरण्मयपुरान्तस्थाय नमः। सूर्यमण्डलमध्यगाय नमः। कराहति विध्वस्तसिन्धुसलिलाय नमः। पूषदन्तभिदे नमः। ॐ माङ्गकेली कुतुकिने नमः। मुक्तिदाय नमः। कुलपालनाय नमः। किरीटिने नमः। कुण्डलिने नमः। हारिणे नमः। वनमालिने नमः। मयोमयाय नमः। वैमुख्यदैत्यश्रिये नमः। पादाहतिजितशीतये नमः। सद्यो जातस्वर्णमुञ्जमेखलिने नमः। दुर्निमित्तहृतये नमः। दुःखस्वप्नहृतये नमः। प्रसन्नाय नमः। गुणिने नमः। नादप्रतिष्ठाय नमः। स्वरूपाय नमः। सर्वनेत्राधिवासाय नमः। वीरासनाश्रियाय नमः। पीताम्बराय नमः। खड्गरदाय नमः। खल्डेन्दुकृतशेखराय नमः। चित्राङ्गश्यामदशनाय नमः। फालचन्द्राय नमः। चतुर्भुजाय नमः। ॐ गणेश्वराय नमः। ॐ गणक्रीडाय नमः। ॐ गणनाथाय नमः। ॐ गणाधिपाय नमः। ॐ एकदंष्टाय नमः। ॐ वक्रतुण्डाय नमः। ॐ गजवक्त्राय नमः। ॐ महोदराय नमः। ॐ लम्बोदराय नमः। ॐ धूम्रवर्णाय नमः। ॐ विकटाय नमः। ॐ विघ्ननायकाय नमः। ॐ सुमुखाय नमः। ॐ दुर्मुखाय नमः। ॐ बुद्धाय नमः। ॐ विघ्नराजाय नमः। ॐ गजाननाय नमः। ॐ भीमाय नमः। ॐ प्रमोदाय नमः। ॐ आमोदाय नमः। ॐ सुरानन्दाय नमः। ॐ मदोत्कटाय नमः। ॐ हेरम्बाय नमः। ॐ संबराय नमः। ॐ शम्भवे नमः। ॐ लम्बकर्णाय नमः। ॐ महाबलाय नमः। ॐ नन्दनाय नमः। ॐ अल्मपटाय नमः। ॐ अभीरवे नमः। ॐ मेघनादाय नमः। ॐ गण्यगजाय नमः। ॐ विनायकाय नमः। ॐ विरूपाक्षाय नमः। ॐ धीरसूराय नमः। ॐ वरप्रदाय नमः। ॐ महागणपतये नमः। ॐ बुद्धिप्रियाय नमः। ॐ क्षिप्रप्रसादनाय नमः। ॐ रुद्रप्रियाय नमः। ॐ गणाध्यक्षाय नमः। ॐ उमापुत्राय नमः। ॐ अग्नासनाय नमः। ॐ कुमारगुरुवे नमः। ॐ ईशानपुत्राय नमः। ॐ मूषकवाहनाय नमः। ॐ सिद्धिप्रियाय नमः। ॐ सिद्धिपतये नमः। ॐ सिद्धाय नमः। ॐ सिद्धिविनायकाय नमः। ॐ अविघ्नाय नमः। ॐ तुम्बुरवे नमः। ॐ सिंहवाहनाय नमः। ॐ मोहनीप्रियाय नमः। ॐ कटङ्कटाय नमः। ॐ राजपुत्राय नमः। ॐ सालकाय नमः। ॐ संमिताय नमः। ॐ अमिताय नमः। ॐ कुष्माण्डसां सम्भूत्यै नमः। ॐ दुर्जयाय नमः। ॐ धुर्जयाय नमः। ॐ जयाय नमः। ॐ भूपतये नमः। ॐ भुवनपतये नमः। ॐ भूतानां पतये नमः। ॐ अव्याय नमः। ॐ विश्वकर्त्रे नमः। विश्वमुखाय नमः। विश्वरूपाय नमः। निधये नमः। घृणये नमः। कवये नमः। कवीनां वृषभाय नमः। ब्रह्मण्याय नमः। बृहस्पतये नमः। ज्येष्ठराजाय नमः। निधिपतये नमः। निधिप्रियपतिप्रियाय नमः। हिरण्मयपुरान्तस्थाय नमः। सूर्यमण्डलमध्यगाय नमः। कराहति विध्वस्तसिन्धुसलिलाय नमः। पूषदन्तभिदे नमः। ॐ माङ्गकेली कुतुकिने नमः। मुक्तिदाय नमः। कुलपालनाय नमः। किरीटिने नमः। कुण्डलिने नमः। हारिणे नमः। वनमालिने नमः। मयोमयाय नमः। वैमुख्यदैत्यश्रिये नमः। पादाहतिजितशीतये नमः। सद्यो जातस्वर्णमुञ्जमेखलिने नमः। दुर्निमित्तहृतये नमः। दुःखस्वप्नहृतये नमः। प्रसन्नाय नमः। गुणिने नमः। नादप्रतिष्ठाय नमः। स्वरूपाय नमः। सर्वनेत्राधिवासाय नमः। वीरासनाश्रियाय नमः। पीताम्बराय नमः। खड्गरदाय नमः। खल्डेन्दुकृतशेखराय नमः। चित्राङ्गश्यामदशनाय नमः। फालचन्द्राय नमः। चतुर्भुजाय नमः। ॐ गणेश्वराय नमः। ॐ गणक्रीडाय नमः। ॐ गणनाथाय नमः। ॐ गणाधिपाय नमः। ॐ एकदंष्टाय नमः। ॐ वक्रतुण्डाय नमः। ॐ गजवक्त्राय नमः। ॐ महोदराय नमः। ॐ लम्बोदराय नमः। ॐ धूम्रवर्णाय नमः। ॐ विकटाय नमः। ॐ विघ्ननायकाय नमः। ॐ सुमुखाय नमः। ॐ दुर्मुखाय नमः। ॐ बुद्धाय नमः। ॐ विघ्नराजाय नमः। ॐ गजाननाय नमः। ॐ भीमाय नमः। ॐ प्रमोदाय नमः। ॐ आमोदाय नमः। ॐ सुरानन्दाय नमः। ॐ मदोत्कटाय नमः। ॐ हेरम्बाय नमः। ॐ संबराय नमः। ॐ शम्भवे नमः। ॐ लम्बकर्णाय नमः। ॐ महाबलाय नमः। ॐ नन्दनाय नमः। ॐ अल्मपटाय नमः। ॐ अभीरवे नमः। ॐ मेघनादाय नमः। ॐ गण्यगजाय नमः। ॐ विनायकाय नमः। ॐ विरूपाक्षाय नमः। ॐ धीरसूराय नमः। ॐ वरप्रदाय नमः। ॐ महागणपतये नमः। ॐ बुद्धिप्रियाय नमः। ॐ क्षिप्रप्रसादनाय नमः। ॐ रुद्रप्रियाय नमः। ॐ गणाध्यक्षाय नमः। ॐ उमापुत्राय नमः। ॐ अग्नासनाय नमः। ॐ कुमारगुरुवे नमः। ॐ ईशानपुत्राय नमः। ॐ मूषकवाहनाय नमः। ॐ सिद्धिप्रियाय नमः। ॐ सिद्धिपतये नमः। ॐ सिद्धाय नमः। ॐ सिद्धिविनायकाय नमः। ॐ अविघ्नाय नमः। ॐ तुम्बुरवे नमः। ॐ सिंहवाहनाय नमः। ॐ मोहनीप्रियाय नमः। ॐ कटङ्कटाय नमः। ॐ राजपुत्राय नमः। ॐ सालकाय नमः। ॐ संमिताय नमः। ॐ अमिताय नमः। ॐ कुष्माण्डसां सम्भूत्यै नमः। ॐ दुर्जयाय नमः। ॐ धुर्जयाय नमः। ॐ जयाय नमः। ॐ भूपतये नमः। ॐ भुवनपतये नमः। ॐ भूतानां पतये नमः। ॐ अव्याय नमः। ॐ विश्वकर्त्रे नमः। विश्वमुखाय नमः। विश्वरूपाय नमः। निधये नमः। घृणये नमः। कवये नमः। कवीनां वृषभाय नमः। ब्रह्मण्याय नमः। बृहस्पतये नमः। ज्येष्ठराजाय नमः। निधिपतये नमः। निधिप्रियपतिप्रियाय नमः। हिरण्मयपुरान्तस्थाय नमः। सूर्यमण्डलमध्यगाय नमः। कराहति विध्वस्तसिन्धुसलिलाय नमः। पूषदन्तभिदे नमः। ॐ माङ्गकेली कुतुकिने नमः। मुक्तिदाय नमः। कुलपालनाय नमः। किरीटिने नमः। कुण्डलिने नमः। हारिणे नमः। वनमालिने नमः। मयोमयाय नमः। वैमुख्यदैत्यश्रिये नमः। पादाहतिजितशीतये नमः। सद्यो जातस्वर्णमुञ्जमेखलिने नमः। दुर्निमित्तहृतये नमः। दुःखस्वप्नहृतये नमः। प्रसन्नाय नमः। गुणिने नमः। नादप्रतिष्ठाय नमः। स्वरूपाय नमः। सर्वनेत्राधिवासाय नमः। वीरासनाश्रियाय नमः। पीताम्बराय नमः। खड्गरदाय नमः। खल्डेन्दुकृतशेखराय नमः। चित्राङ्गश्यामदशनाय नमः। फालचन्द्राय नमः। चतुर्भुजाय नमः। ॐ गणेश्वराय नमः। ॐ गणक्रीडाय नमः। ॐ गणनाथाय नमः। ॐ गणाधिपाय नमः। ॐ एकदंष्टाय नमः। ॐ वक्रतुण्डाय नमः। ॐ गजवक्त्राय नमः। ॐ महोदराय नमः। ॐ लम्बोदराय नमः। ॐ धूम्रवर्णाय नमः। ॐ विकटाय नमः। ॐ विघ्ननायकाय नमः। ॐ सुमुखाय नमः। ॐ दुर्मुखाय नमः। ॐ बुद्धाय नमः। ॐ विघ्नराजाय नमः। ॐ गजाननाय नमः। ॐ भीमाय नमः। ॐ प्रमोदाय नमः। ॐ आमोदाय नमः। ॐ सुरानन्दाय नमः। ॐ मदोत्कटाय नमः। ॐ हेरम्बाय नमः। ॐ संबराय नमः। ॐ शम्भवे नमः। ॐ लम्बकर्णाय नमः। ॐ महाबलाय नमः। ॐ नन्दनाय नमः। ॐ अल्मपटाय नमः। ॐ अभीरवे नमः। ॐ मेघनादाय नमः। ॐ गण्यगजाय नमः। ॐ विनायकाय नमः। ॐ विरूपाक्षाय नमः। ॐ धीरसूराय नमः। ॐ वरप्रदाय नमः। ॐ महागणपतये नमः। ॐ बुद्धिप्रियाय नमः। ॐ क्षिप्रप्रसादनाय नमः। ॐ रुद्रप्रियाय नमः। ॐ गणाध्यक्षाय नमः। ॐ उमापुत्राय नमः। ॐ अग्नासनाय नमः। ॐ कुमारगुरुवे नमः। ॐ ईशानपुत्राय नमः। ॐ मूषकवाहनाय नमः। ॐ सिद्धिप्रियाय नमः। ॐ सिद्धिपतये नमः। ॐ सिद्धाय नमः। ॐ सिद्धिविनायकाय नमः। ॐ अविघ्नाय नमः। ॐ तुम्बुरवे नमः। ॐ सिंहवाहनाय नमः। ॐ मोहनीप्रियाय नमः। ॐ कटङ्कटाय नमः। ॐ राजपुत्राय नमः। ॐ सालकाय नमः। ॐ संमिताय नमः। ॐ अमिताय नमः। ॐ कुष्माण्डसां सम्भूत्यै नमः। ॐ दुर्जयाय नमः। ॐ धुर्जयाय नमः। ॐ जयाय नमः। ॐ भूपतये नमः। ॐ भुवनपतये नमः। ॐ भूतानां पतये नमः। ॐ अव्याय नमः। ॐ विश्वकर्त्रे नमः। विश्वमुखाय नमः। विश्वरूपाय नमः। निधये नमः। घृणये नमः। कवये नमः। कवीनां वृषभाय नमः। ब्रह्मण्याय नमः। बृहस्पतये नमः। ज्येष्ठराजाय नमः। निधिपतये नमः। निधिप्रियपतिप्रियाय नमः। हिरण्मयपुरान्तस्ताय नमः। सूर्यमण्डलमध्यगाय नमः। कराहति विध्वस्त सिन्धु सलिलाय नमः। पूषदन्तभिदे नमः। ॐ माङ्गकेली कुतुकिने नमः। मुक्तिदाय नमः। कुलपालनाय नमः। किरीटिने नमः। कुण्डलिने नमः। हारिणे नमः। वनमालिने नमः। मयोमयाय नमः। वैमुख्यदैत्यश्रिये नमः। पादाहतिजितशीतये नमः। सद्यो जात स्वर्णमुञ्जमेखलिने नमः। दुर्निमित्तहृतये नमः। दुःखस्वप्नहृतये नमः। प्रसन्नाय नमः। गुणिने नमः। नादप्रतिष्ठाय नमः। स्वरूपाय नमः। सर्वनेत्राधिवासाय नमः। वीरासनाश्रियाय नमः। पीताम्बराय नमः। खड्गरदाय नमः। खल्डेन्दुकृतशेखराय नमः। चित्राङ्गश्यामदशनाय नमः। फालचन्द्राय नमः। चतुर्भुजाय नमः। ॐ गणेश्वराय नमः। ॐ गणक्रीडाय नमः। ॐ गणनाथाय नमः। ॐ गणाधिपाय नमः। ॐ एकदंष्टाय नमः। ॐ वक्रतुण्डाय नमः। ॐ गजवक्त्राय नमः। ॐ महोदराय नमः। ॐ लम्बोदराय नमः। ॐ धूम्रवर्णाय नमः। ॐ विकटाय नमः। ॐ विघ्ननायकाय नमः। ॐ सुमुखाय नमः। ॐ दुर्मुखाय नमः। ॐ बुद्धाय नमः। ॐ विघ्नराजाय नमः। ॐ गजाननाय नमः। ॐ भीमाय नमः। ॐ प्रमोदाय नमः। ॐ आमोदाय नमः। ॐ सुरानन्दाय नमः। ॐ मदोत्कटाय नमः। ॐ हेरम्बाय नमः। ॐ संबराय नमः। ॐ शम्भवे नमः। ॐ लम्बकर्णाय नमः। ॐ महाबलाय नमः। ॐ नन्दनाय नमः। ॐ अल्मपटाय नमः। ॐ अभीरवे नमः। ॐ मेघनादाय नमः। ॐ गण्यगजाय नमः। ॐ विनायकाय नमः। ॐ विरूपाक्षाय नमः। ॐ धीरसूराय नमः। ॐ वरप्रदाय नमः। ॐ महागणपतये नमः। ॐ बुद्धिप्रियाय नमः। ॐ क्षिप्रप्रसादनाय नमः। ॐ रुद्रप्रियाय नमः। ॐ गणाध्यक्षाय नमः। ॐ उमापुत्राय नमः। ॐ अग्नासनाय नमः। ॐ कुमारगुरुवे नमः। ॐ ईशानपुत्राय नमः। ॐ मूषकवाहनाय नमः। ॐ सिद्धिप्रियाय नमः। ॐ सिद्धिपतये नमः। ॐ सिद्धाय नमः। ॐ सिद्धिविनायकाय नमः। ॐ अविघ्नाय नमः। ॐ तुम्बुरवे नमः। ॐ सिंहवाहनाय नमः। ॐ मोहनीप्रियाय नमः। ॐ कटङ्कटाय नमः। ॐ राजपुत्राय नमः। ॐ सालकाय नमः। ॐ संमिताय नमः। ॐ अमिताय नमः। ॐ कुष्माण्डसां सम्भूत्यै नमः। ॐ दुर्जयाय नमः। ॐ धुर्जयाय नमः। ॐ जयाय नमः। ॐ भूपतये नमः। ॐ भुवनपतये नमः। ॐ भूतानां पतये नमः। ॐ अव्याय नमः। ॐ विश्वकर्त्रे नमः। विश्वमुखाय नमः। विश्वरूपाय नमः। निधये नमः। घृणये नमः। कवये नमः। कवीनां वृषभाय नमः। ब्रह्मण्याय नमः। बृहस्पतये नमः। ज्येष्ठराजाय नमः। निधिपतये नमः। निधिप्रियपतिप्रियाय नमः। हिरण्मयपुरान्तस्ताय नमः। सूर्यमण्डलमध्यगाय नमः। कराहति विध्वस्त सिन्धु सलिलाय नमः। पूषदन्तभिदे नमः। ॐ माङ्गकेली कुतुकिने नमः। मुक्तिदाय नमः। कुलपालनाय नमः। किरीटिने नमः। कुण्डलिने नमः। हारिणे नमः। वनमालिने नमः। मयोमयाय नमः। वैमुख्यदैत्यश्रिये नमः। पादाहतिजितशीतये नमः। सद्यो जात स्वर्णमुञ्जमेखलिने नमः। दुर्निमित्तहृतये नमः। दुःखस्वप्नहृतये नमः। प्रसन्नाय नमः। गुणिने नमः। नादप्रतिष्ठाय नमः। स्वरूपाय नमः। सर्वनेत्राधिवासाय नमः। वीरासनाश्रियाय नमः। पीताम्बराय नमः। खड्गरदाय नमः। खल्डेन्दुकृतशेखराय नमः। चित्राङ्गश्यामदशनाय नमः। फालचन्द्राय नमः। चतुर्भुजाय नमः। श्री गणेश अष्टोत्तर शतनामावली संपूर्ण।